शुक्लांबरधरं विष्णुं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। ध्यानश्लोकम्। पीताम्बरं करविराजितशङ्खचक्रगौमोदकी पीताम्बरं करविराजितशङ्खचक्रगौमोदकी सरसिजं करुणासमुद्रम् सरसिजं करुणासमुद्रम् राधा सहायमतिसुन्दरमन्दहासम् राधा सहायमतिसुन्दरमन्दहासम् वातालयेशमनिशम् वातालयेशमनिशम् हृदि भावयामि। हृदि भावयामि। नमस्ते। दशकं 1 भगवत् स्वरूपं महात्म्यं च। सान्द्रानन्दावबोधात्मकम् सान्द्रानन्दावबोधात्मकम् अनुपमितम् अनुपमितं कालदेशावधिभ्याम् कालदेशावधिभ्याम् सान्द्रानन्दावबोधात्मकम् सान्द्रानन्दावबोधात्मकम् अनुपमितम् अनुपमितं कालदेशावधिभ्याम् कालदेशावधिभ्याम् निर्मुक्तं नित्यमुक्तम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निगमशतसहस्रेण निर्भास्यमानम् निर्भास्यमानं निर्मुक्तं नित्यमुक्तम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निगमशतसहस्रेण निर्भास्यमानम् निर्भास्यमानम् अस्पष्टं दृष्टमात्रे अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् धात्मकं ब्रह्मतत्त्वम् अस्पष्टं दृष्टमात्रे अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् धात्मकं ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् तत्तावद्भाति साक्षात् गुरुपवनपुरे गुरुपवनपुरे हन्तभाग्यं जनानाम् हन्तभाग्यं जनानाम् तत्तावद्भाति साक्षात् तत्तावद्भाति साक्षात् गुरुपवनपुरे गुरुपवनपुरे हन्तभाग्यं जनानाम् हन्तभाग्यं जनानाम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्याम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्याम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम्
तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम् तत्तावत् बाधि साक्षात् गुरुपवनपुरे अन्धभाग्यं जनानाम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम् एवं दुर्लभ्य वस्तु एवं दुर्लभ्य वस्तु न्यपि सुलभतया न्यपि सुलभतया हस्तलब्धे यदन्यत् हस्तलब्धे यतन्यत् एवं दुर्लभ्य वस्तु एवं दुर्लभ्य वस्तु न्यपि सुलभतया न्यपि सुलभतया हस्तलब्धे यदन्यत् हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा तन्वा वाचा धिया वा भजति बत जनः भजति बत जनः क्षुद्रतैव स्फुटेयम् क्षुद्रदैव स्फुटेयम् तन्वा वाचा धिया वा तन्वा वाचा धिया वा भजति बत जनः भजति बत जनः क्षुद्रतैव स्फुटेयम् क्षुद्रदैव स्फुटेयम् एते तावद्वयं तु एते तावद्वयं तु स्थिरतरमनसा स्थिरतरमनसा विश्वपीडापहत्यै विश्वपीडापहत्यै एते तावद्वयं तु एते तावद्वयं तु स्थिरतरमनसा स्थिरतरमनसा विश्वपीडापहत्यै विश्वपीडापहत्यै निःशेषात्मानमेनम् निःशेषात्मानमेनं गुरुपवनपुरा गुरुपवनपुरा दिशमेवाश्रयामः दिशमेवाश्रयामः निःशेषात्मानमेनम् निःशेषात्मानमेनं गुरुपवनपुरा गुरुपवनपुरा दिशमेवाश्रयामः दिशमेवाश्रयामः एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रदैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुरा दिशमेवाश्रयामः निःशेषात्मानमेनं गुरुपवनपुरा दिशमेवाश्रयामः
एवं दुर्लभ्य वस्तून्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनम् गुरुपवनपुरा दीशमेवाश्रयामः सत्वं यत्तत्पराभ्याम् सत्वं यत्तत्पराभ्याम् अपरिकलनतो अपरिकलनतो निर्मलं तेन तावद् निर्मलं तेन तावत् सत्वं यत्तत्पराभ्याम् सत्वं यत्तत्पराभ्याम् अपरिकलनतो अपरिकलनतो निर्मलं तेन तावद् निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः वपुरिति बहुशः श्रूयते व्यासवाक्यम् श्रूयते व्यासवाक्यम् भूतैर्भूतेन्द्रियैस्ते भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः वपुरिति बहुशः श्रूयते व्यासवाक्यम् श्रूयते व्यासवाक्यम् तत्स्वच्छद्वात्यदच्चात् तत्सच्चत्वाद्यदच्चात् दितपरसुकचित् दितपरसुखचित् गर्भनिर्भासरूपम् गर्भनिर्वासरूपम् तत्स्वच्छत्वाद्यदच्चात् तत्स्वच्छत्वाद्यदच्चात् दितपरसुखचित् दितपरसुखचित् गर्भनिर्भासरूपम् गर्भनिर्वासरूपम् तस्मिन् धन्या रमन्ते तस्मिन् तन्या रमन्ते श्रुतिमतिमधुरे श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सुग्रहे विग्रहे ते तस्मिन् धन्या रमन्ते तस्मिन् तन्या रमन्ते श्रुतिमतिमधुरे श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सुग्रहे विग्रहे ते सत्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावद् तत्त्वं यत् तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्चादितपरसुखचिद् गर्भनिर्भासरूपम् तत्स्वच्छत्वाद्यदच्चादितपरसुखचित् गर्भनिर्वासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते तस्मिन् तन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सत्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्
तत्स्वच्छद्वाद्यदच्चादितपरसुखचिद् गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निरवधि परमानन्दपीयूषरूपे निष्कम्पे नित्यपूर्णे निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता निर्लीना नेकमुक्ता वलिसुभगतमे वलिसुभगदमे निर्मलब्रह्मसिन्धौ निर्मलब्रह्मसिन्धौ निर्लीनानेकमुक्ता निर्लीलानेकमुक्ता वलिसुभगतमे वलिसुभगदमे निर्मलब्रह्मसिन्धौ निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं कल्लोल्लोल्लासतुल्यं खलु विमलतरं खलु विमलतरं सत्त्वमाहुस्तदात्मा तत्त्वमाहुस्तदात्मा कल्लोलोल्लासतुल्यं कल्लोल्लोल्लासतुल्यं खलु विमलतरं खलु विमलतरं सत्त्वमाहुस्तदात्मा सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं तस्मान्नो निष्कलस्त्वं सकल इति वचः सकल इति वचः त्वत्कला स्वेव भूमन् तत्कला स्वेव भूमन् कस्मान्नो निष्कलस्त्वं कस्मान्नो निष्कलस्त्वं सकल इति वचः सकल इति वचः त्वत्कला स्वेव भूमन् त्वत्कला स्वेव भूमन् निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता वलिसुभगतमे निर्मलब्रह्मसिन्धौ निर्लीलानेकमुक्ता वलिसुभगदमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्ततात्मा कल्लोल्लोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कला स्वेव भूमन् तस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कला स्वेव भूमन् निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता वलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोल्लोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कला स्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्याम्
यत्क्रियाम् ईक्षणाख्याम् निर्व्यापारोऽपि निष्कारणमजभजसे निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्याम् यत्क्रियाम् ईक्षणाख्याम् तेनैवोदेति लीना तेनैवोदैति लीनाम् प्रकृतिरसति कल्पापि कल्पादिकाले प्रकृतिरसति कल्पापि कल्पादिकाले तेनैवोदेति लीना तेनैवोदैति लीना प्रकृतिरसति कल्पापि कल्पादिकाले प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशम् तस्या संशुद्धमंशम् कमपि तमतिरो कमपि तमतिरो धायकं सत्वरूपम् दायकं सत्वरूपम् तस्या संशुद्धमंशं कमपि तमतिरो तस्या संशुद्धमंशं कमपि तमतिरो धायकं सत्वरूपम् दायकं सत्वरूपम् सत्वं धृत्वा दधासि सत्वं धृत्वा ददासि स्वमहिमविभवा कुण्ठ स्वमहिमविभवा कुण्ठ वैकुण्ठरूपम् वैकुण्ठरूपम् सत्वं धृत्वा दधासि सत्वं धृत्वा ददासि स्वमहिमविभवा कुण्ठ स्वमहिमविभवा कुण्ठ वैकुण्ठरूपम् वैकुण्ठरूपम् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्याम् निर्व्यापारोऽपि निर्कारणमजभजसे यत्क्रियाम् ईक्षणाख्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तेनैवोदैति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्वरूपम् तस्या संशुद्धमंशं कमपि तमतिरो दायकं सत्वरूपम् सत्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठ वैकुण्ठरूपम् सत्वं धृत्वा ददासि स्वमहिमविभवा कुण्ठ वैकुण्ठरूपम् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरो धायकं सत्वरूपम् सत्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला तत्ते प्रत्यक्रता धारातरदलितकला यावळी केळिकारम् यावळी केलिकारम् तत्ते प्रत्यग्रधाराधरललितकला तत्ते प्रत्यक्रतारातरललितकला यावळी केळिकारम्
यावली केलिकारम् लावण्यस्यैकसारम् लावण्यस्यैकसारम् सुकृतिजनदृशाम् सुकृतिजनदृशाम् पूर्णपुण्यावतारम् पूर्णपुण्यावतारम् लावण्यस्यैकसारम् लावण्यस्यैकसारम् सुकृतिजनदृशाम् सुकृतिजनदृशाम् पूर्णपुण्यावतारम् पूर्णपुण्यावतारम् लक्ष्मीनिशङ्कलीला लक्ष्मी निःशङ्कलीला निलयनममृत निलयनम् अमृत स्यन्दसन्दोहमन्तः यन्दसन्दोहमन्तः लक्ष्मीनिशङ्कलीला लक्ष्मी निःशङ्कलीला निलयनममृत निलयनममृत स्यन्दसन्दोहमन्तः यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानाम् सिञ्चत् सञ्चिन्तकानाम् वपुरनुकलये अपुरनुकलये मारुतागारनाथ मारुताघारनाथ सिञ्चत् सञ्चिन्तकानाम् सिञ्चत् सञ्चिन्तकानाम् वपुरनुकलये वपुरनुकलये मारुतागारनाथ मारुतागारनाथ तत्ते प्रत्यग्रधाराधरललितकला यावळी केळिकारम् तत्ते प्रत्यग्रतारातरललितकलां यावली केलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशाम् पूर्णपुण्यावतारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिशङ्कलीला निलयनममृत स्यन्दसन्दोहमन्तः लक्ष्मी निःशङ्कलीला निलयनममृत स्यन्दसन्तोहमन्तः सिञ्चत् सञ्चिन्तकानाम् वपुरनुकलये मारुतागारनाथ किञ्चित् सञ्चिन्तकानां वपुरनुकलये मारुताघारनाद तत्ते प्रत्यग्रधाराधरललितकला यावळी केळिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशाम् पूर्णपुण्यावतारम् लक्ष्मीनिशङ्कलीला निलयनममृत स्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानाम् वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा कष्टाते सृष्टिचेष्टा बहुतरभवखे बहुतरभवके दावः जीवभाजाम् दावः जीवभाजाम् कष्टाते सृष्टिचेष्टा कष्टाते सृष्टिचेष्टा बहुतरभवखे बहुतरभवके दावः जीवभाजाम् दावः जीवभाजाम् इत्येवं पूर्वमालो इत्येवं पूर्वमालो चितमजितमया चितमजितमया नैव मद्याभिजाने
नैव मद्याभिजाने इत्येवं पूर्वमालो इत्येवं पूर्वमालो चितमजितमया चितमजितमया नैव मद्याभिजाने नैव मद्याभिजाने नो चेज्जीवाः कथं वा नो चेज्जीवा कथं वा मधुरतरमिदं मधुरतरमितं त्वद्वपुश्चिद्रसार्द्रम् त्वत्वपुश्चिद्रसाद्रम् नो चेज्जीवाः कथं वा नो चेज्जीवा कथं वा मधुरतरमिदं मधुरतरमितं त्वद्वपुश्चित्रसार्द्रम् त्वत्वपुश्चित्रसाद्रम् नेत्रैः श्रोत्रैश्च पीत्वा नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम् परमरससुधां बोधिपूरे रमेरन् बोधिपूरे रमेरन् नेत्रैः श्रोत्रैश्च पीत्वा नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम् परमरससुधां बोधिपूरे रमेरन् बोधिपूरे रमेरन् कष्टाते सृष्टिचेष्टा बहुतरभवखे दावः जीवभाजाम् कष्टाते सृष्टिचेष्टा बहुतरभवके दावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रम् नो चेज्जिह्वा कथं वा मधुरतरमितं त्वत्वपुश्चित्रसाद्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् कष्टाते सृष्टिचेष्टा बहुतरभवखे दावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते नम्राणां सन्निधत्ते सततमपि सततमपि पुरस्तैर् अभ्यर्थितान् अभ्यर्थितान् नम्राणां सन्निधत्ते नम्राणां सन्निधत्ते सततमपि सततमपि पुरस्तैर् अभ्यर्थितान् अभ्यर्थितान् अप्यर्थान् कामानजस्रम् अभ्यर्तान् कामानजस्रम् वितरति परमानन्द वितरति परमानन्द सान्द्रां गतिं च सान्द्रां गतिं च अप्यर्थान् कामानजस्रम् अभ्यर्तान् कामानजस्रम्
वितरति परमानन्द वितरति परमानन्द सान्द्रां गतिं च सान्द्रां गतिं च इत्थं निःशेषलभ्यो इत्थं निःशेषलभ्यो निरवधिकफलः निरवधिकफलः पारिजातो हरे त्वम् पारिजातो हरे त्वम् इत्थं निःशेषलभ्यो इत्थं निःशेषलभ्यो निरवधिकफलः निरवधिकफलः पारिजातो हरे त्वम् पारिजातो हरे त्वम् क्षुद्रं तं शक्रवाटी शूद्रं तं चक्रवाटी द्रुममभिलषति द्रुममपि लशति व्यर्थमर्थिव्रजोऽयम् व्यर्थमर्त्यव्रजोऽयम् क्षुद्रं तं शक्रवाटी शूद्रं तं चक्रवाटी द्रुममभिलषति द्रुममपि लशते व्यर्थमर्तिव्रजोऽयम् व्यर्थमर्त्यव्रजोऽयम् नम्राणां सन्निधत्ते सततमपि पुरस्तैरभ्यर्थितान् नम्राणां सन्निधत्ते सततमपि पुरस्तैरभ्यर्थितान् अप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च अभ्यर्तान् कामानजस्त्रं विदरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम् क्षुद्रं तं चक्रवाटी द्रुममपि लशते व्यर्थमर्त्यव्रजोऽयम् नम्राणां सन्निधत्ते सततमपि पुरस्तैरभ्यर्थितान् अप्यर्थान् कामानजस्रं वितरति परमानन्द सान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम् कारुण्यात् काममन्यम् कारुण्यात् काममन्यं ददति खलु परे ददति खलु परे स्वात्मदस्त्वं विशेषात् स्वात्मदस्त्वं विशेषात् कारुण्यात् काममन्यम् कारुण्यात् काममन्यं ददति खलु परे ददति खलु परे स्वात्मदस्त्वं विशेषात् स्वात्मदस्त्वं विशेषात् ऐश्वर्यादिशतेऽन्ये ऐश्वर्यादिशतेऽन्ये जगति परजने जगति परजने स्वात्मनोऽपीश्वरस्त्वम् स्वात्मनोऽपीश्वरस्त्वम् ऐश्वर्यादिशतेऽन्ये ऐश्वर्यादिशतेऽन्ये जगति परजने जगति परजने स्वात्मनोऽपीश्वरस्त्वम् स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति त्वय्युच्चैरारमन्ति प्रतिपदमधुरे
प्रतिपदमधुरे चेतना स्फीतभाग्याः चेतना स्फीतभाग्याः त्वय्युच्चैरारमन्ति त्वय्युच्चैरारमन्ति प्रतिपदमधुरे प्रतिपदमधुरे चेतना स्फीतभाग्याः चेतना स्फीतभाग्याः त्वं चात्मा राम एव त्वं चात्मा राम एव यतुलगुणगणाधार यतुलगुणगणाधार शौरे नमस्ते शौरे नमस्ते त्वं चात्मा राम एव त्वं चात्मा राम एव यतुलगुणगणाधार यतुलगुणगणाधार शौरे नमस्ते शौरे नमस्ते कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् कारुण्यात् काममन्यं तदति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादिशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् ऐश्वर्यादिशदेने जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वं चात्मा राम एव त्यतुलगुणगणाधार शौरे नमस्ते त्वं चात्मा राम एव त्वतुलगुणगणाधार शौरे नमस्ते कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादिशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वं चात्मा राम एव त्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश ऐश्वर्यं शङ्करादीश वरविनियमनं वरविनियमनं विश्वतेजोहराणाम् विश्वतेजोहराणाम् ऐश्वर्यं शङ्करादीश ऐश्वर्यं शङ्करादीश वरविनियमनं वरविनियमनं विश्वतेजोहराणाम् विश्वतेजोहराणाम् तेजस्संहारि वीर्यम् तेजःसंहारि वीर्यम् विमलमपि यशो विमलमपि यशो निःस्पृहैश्चोपगीतम् निःस्पृहैश्चोपगीतम् तेजस्संहारि वीर्यम् तेजःसंहारि वीर्यम् विमलमपि यशो विमलमपि यशो निःस्पृहैश्चोपगीतम् निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्री अङ्गाशङ्गा सदा श्री रखिलविदसिन रकिलविदसिन वापिते सङ्गवार्ता वापिते सङ्गवार्ता अङ्गासङ्गा सदा श्री
अंगासंगा सदा श्री रखिलविदसिन रकिलविदसिन क्वापि ते सङ्गवार्ता वापि ते संगवार्ता तद्वाता गारवासिन् तद्वादागारवासिन् मुरहर भगवच्छब्द मुरहर भगवच्छब्द मुख्याश्रयोऽसि मुख्याश्रयोऽसि तद्वाता गारवासिन् तद्वादागारवासिन् मुरहर भगवच्छब्द मुरहर भगवच्छब्द मुख्याश्रयोऽसि मुख्याश्रयोऽसि ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणाम् ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणाम् तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोभगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसिन क्वापि ते सङ्गवार्ता अङ्गासङ्गा सदा श्री रकिलविदसिन वापि ते सङ्गवार्ता तद्वाता गारवासिन् मुरहर भगवच्छब्द मुख्याश्रयोऽसि तद्वादागारवासिन् मुरहर भगवच्छब्द मुख्याश्रयोऽसि ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणाम् तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसिन क्वापि ते सङ्गवार्ता तद्वाता गारवासिन् मुरहर भगवच्छब्द मुख्याश्रयोऽसि सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पा चरणं नारायण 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 नारायण